ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवपुतोदगिषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यातयुषः शिवतमा शिवम् बभूवते धनुः शिवाशरव्या यातपतयानो रुद्रमृडया याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिजाकशीः यामिषम् गिरिशन्तहस्ते विभक्ष्यस्तवे शिवाङ्गिरित्रताम् कुरु माहि पुंसेः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिद्यकथयक्ष्मगुम् सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अधीगश्च सर्वाण्यम्भजन् सर्वाश्च जातु धान्यः असौजस्ताम्रो अरुणबुध बभ्रस्सु मङ्गलः ये चेमागुम् रुद्र अभितो दिक्षु श्रुताः सहस्रसो मीशागुम्भेडयीमहे असौयो वसर्पतिनीलग्रीवो विलोहितः उतैनम् गोप अदृशन्नदृशन्नुतहार्यः उतैनम् विश्वभूतानि स दृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेघुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो गरन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोज्या याश्च ते हस्तगिषवः पराता भगवो वप अवतर्त्य धनस्त्वगुम् सहस्राक्षसते शुभे निशील्य शल्यानाम् मुखा शिवो नः सुमना भव विद्यम् धनः कपर्धिनो विशल्यो वानवागुम् उत अनेशन्नस्येषव आभुरस्य रिषङ्गधिः याते हेतुर्मेषुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातदाय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने वरिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो जयिषुधिस्तवाले अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः स्वस्पिञ्जराय त्विषीमते पथीनाम् पतये नमो नमो बभ्रुषाय विव्याधिनेन्द्राणाम् पतये नमो नमो हरिकेशायोपवीदिने पुष्टानाम् पतये नमो नमो भवस्य हेती जगताम् पतये नमो नमो रुद्राय काविने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये नमो नमो उच्चे घोषाय क्रन्दयते बद्धीनाम् पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः नमः सखमाणाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः प्रभुभाय निषङ्गिने स्तेनानाम् पतये नमो नमो निषङ्गिन इडुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते स्थायूनाम् पतये नमो नमो निजैरवे परिचरायारण्यानाम् पतये नमो नमः सृगाभिभ्यो जिगागुंसद्भ्यो मुष्णताम् पतये नमो नमो सिमभ्यो नक्तञ्चरभ्यः प्रकृन्तानाम् पतये नमो नम उष्णेशिने गिरिशराय कुलुञ्चानाम् पतये नमो नम इषुमभ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपभ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः
नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुम्हतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विलोपेभ्यो विश्वलोपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्वनेभ्यश्च वो नमो नमः स्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च गर्भिष्ठाय च नमो मेढुष्टमाय चेतुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवेकाजिराय च नमः शीघ्राय शेभ्याय च नमः ऊर्म्याय च वस्वम्याय च नमः श्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमो वर्वर्याय च खल्याय च नमः श्लोक्याय च अवधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आजुषेनाय च आसुरथाय च नमः शूराय च अभिन्धते च नमो गर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रभृशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च धीमते च नमस्तीक्ष्णे च वेजायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वस्याय च नमः काट्याय च नेप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशम्बाय च नमः कोप्याय च वट्याय च नमो वश्याय च वश्याय च नमो मेघ्याय च विद्युद्ध्याय च नमः ईध्र्याय च धप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्द्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेथ्याय च कोल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय लाद्याय च नमः षष्ट्याय च भेन्याय च नमः श्रीकत्याय च प्रभाग्याय च नमः इरण्याय च प्रवत्स्याय च नमः किकंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेट्याय च नमः कार्याय च लक्वरेष्ठाय च नमो हृदयाय च नभेष्ट्याय च नमः पागुम्भव्याय च रजस्याय च नमः सुष्ट्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः पूर्व्याय च सूर्याय च नमः पर्ण्याय च वर्णसद्याय च नमो भगुरमाणाय च विघ्नते च नमः खिलते च प्रखिलते च नमो वक्किरिकेभ्यो देवानागुङ्गतयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धतस्पते दरिद्रन्नीललोहिता हेषाम् पुरुषाणामेषाम् पशूनाम् माभेर्मा रोमो येषाम् किञ्चनापमत् याते रुद्रशिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी दयानो मृडजीवसे हिमागुम् रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः समसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छञ्जयोश्च मनुराय च पिता तदस्यामतवरुद्रः प्रणीतौ मानो महान्तमुतमानो अर्भगम् मानवुक्षन्तमुतमानवुक्षितम्
मानोऽवधेः पितरम् मोदमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषिमानो गोढुमानो अश्वेदुरीरिषः वीरान्मानो रुद्रभावितो मधीरहविष्मन्तो नमसा विधेमते आरात्रे गोघ्नपुरवोर्षघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधिजदेव ब्रोक्यथा च नः शर्म यच्छद्विबर्हाः स्तुते श्रुतम् गर्तसदयुवानम् मृगन्न भीममुपहत्ममुग्रम् मृडा च रित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निव पन्तु सेनाः परिणो रुद्रस्य हेतुरवृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामकमभ्यस्तनश्वमेध्वस्तोकायतनजाय मृडय मीरुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्यम् वसान आचर विनाकम् बिभ्रदागहि निगिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम्हेतयोऽन्यमस्मन्निव पम्पुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधी सहस्राणि सहस्रशो ये रुद्रादिभूम्या तेडागुम् सहस्रयोजने वधन्वाणि तन्मसि अस्मिन् महत्यर्नवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठाः शर्वा अधाक्षमाचराः नीलग्रीवाश्चितिकण्ठादिवगुम् रुद्रा उपश्रुताः ये वृक्षेषु तस्मिन् जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कवर्धिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम् पथिरक्षय ऐलवृथाय व्युधः ये तीर्थानि प्रचरन्ति शिखावन्तो निषङ्गिणः एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुम् सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या ये अन्तरिक्षे ये दिवि ये डावन्नम् वातो वर्षमिषभस्तेभ्यो दश प्राचेर्दश दक्षिणादश प्रदेशे दशोदीचे दशोद्भास्तेभ्यो नमस्ते नो मृडयन्तु तेजम् विष्णो यश्च नोद्वेष्टितम् भोजम् भेदधामि।